मित्राणि, अहं किं करोमि? अहं वाचनं करोमि। अद्य वयं वाचनस्य विषये 5 सरलवाक्यानि पठिष्यामः। अहम् अग्रे वदामि, भवन्तः अनुवदन्तु। छात्राः पुस्तकानां वाचनं कुर्वन्ति। छात्राः पुस्तकानां वाचनं कुर्वन्ति। बाल्यकाले वाचनं ज्ञानवर्धकम् अस्ति। बाल्यकाले वाचनं ज्ञानवर्धकम् अस्ति। वाचनं हितकारकम् अस्ति। वाचनं हितकारकम् अस्ति। वाचनं मनोरञ्जकं लाभदायकं च अस्ति। वाचनं मनोरञ्जकं लाभदायकं च अस्ति। वाचनं सदभ्यासः अस्ति। वाचनं सदभ्यासः अस्ति। यः पठति सः एव उन्नतिं प्राप्नोति। एतानि सरलवाक्यानि पुनः पुनः पठन्तु, पुनः पुनः वदन्तु। संस्कृतं पठन्तु, संस्कृतं वदन्तु। पुनर्मिलामः। नमो नमः।